ॐ श्रीमहालक्ष्म्यै नमः। अथ श्रीसूक्तम्। ध्यानम्। ॐ या श्रीः स्वयं सृगतीनां भवनेष्वलक्ष्मी पापात्मनां कृतधेयां हृदयेषु बुद्धिः श्रद्धा सदां कुलजना प्रभवस्य लज्जा तां त्वां नतः स्म परिपालय देवि विश्वम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वम्बुरसानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वह वै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपह वै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपह वै श्रियम्। मनसः काममाकूतिं वाचः सत्यमसीमहे पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकिलितवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वम्बुरुसानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह वै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपह वै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपह वै श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः। श्रयतां यशः। कर्दमेन प्रजाभूतां वै सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम्। अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु वां देवसखः कीर्तिश्च वणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां। मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः शयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वानि विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ इदं महालक्ष्मै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियां। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवर्णे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियम्। मनसः काममाकूतिं वाचः सत्तमसेमहे पशूनामरूपमन्यस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवै श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तो वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियम्। मनसः काममाकूतिं वाचः सत्तमसीमहि पशूनामरूपमन्यस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं। तृप्यन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रबद्धे लक्ष्मीर्वेणस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोदविल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु वां देवसखः कीर्तिश्च वणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां। मनसः काममाकूतिं वाचः सत्यमसीमहि पशो नाम रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिगलितव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वानि विन्देयं पुरुषाणः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ इदं महालक्ष्मै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णजिदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियां। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियम्। मनसः काममाकूतिं वाचः सत्यमसीमहि पशो नाम रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितव समे गृहे निच देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवरला तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे। आदित्यवर्णे तपसोऽति जातो वनस्पतिस्तो वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहि पशूनामरूपमन्यस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूतां मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां मृडे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु वां देवसखः कीर्तिश्च वणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो। जातवेदो म आवह आद्रां यः कर्णीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वानि विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ॐ इदं महालक्ष्मै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वह वै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपह वै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह वै श्रियम्। मनसः काममाकूतिं वाचः सत्यमसेमहे पशूनामरूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह वै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपह वै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह वै श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा। कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम्। अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शीर्मार्देवी अजुस्तां। कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु वां देवसखः कीर्तिश्च वणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद् मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां। मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः स यदाम्यसः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वानि विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ इदं महालक्ष्मै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै शीर्मार्देवी अजुस्तां। कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियां। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद् मे गृहात्। कन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियम्। मनसः काममाकूतिं वाचः सत्यमसीमहे पशूनामरूपमन्नस्य मयि श्रीः श्रयदां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवै श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे। आदित्यवर्णे तपसोति जातो वनस्पतिस्तो वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां मृडे। आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु वां देवसखः कीर्तिश्च वणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद् मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपः वै श्रियां। मनसः काममाकूतिं वाचः सत्यमसीमहि पशो नामरूपमन्नस्य मयि श्रीः स यदाम्यसः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिगलीतव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वानि विन्देयं पुरुषानः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ इदं महालक्ष्मै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः। अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वह वै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपः वै श्रियां। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद् मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपः वै श्रियम्। मनसः काममाकूतिं वाचः सत्यमसीमहि पशो नामरूपमन्नस्य मयि श्रीः श्रयदाम्यसः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितव समे गृहे निच देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः। अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा। माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवरला तामिहोपवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां मृडे। आदित्यवर्णे तपसोऽति जातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः कर्णीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शीर्मार्देवी अजुस्तां। कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां मृडे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु वां देवसखः कीर्तिश्च वणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः स यदां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः कर्णीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वानि विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ॐ इदं महालक्ष्म्यै नमः। ॐ। हिरण्यवर्णां हरिणीं सुवर्णजिदस्त्रयां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वम्बुरसानः। अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वह वै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपह वै श्रियां। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपह वै श्रियम्। मनसः काममाकूतिं वाचः सत्यमसीमहे पशूनामरूपमन्यस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह। आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरणमयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वम्बुरुसानः। अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह वै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपह वै श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तो वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपह वै श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्यस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह। आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरणमयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो। लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रबग्धे लक्ष्मीर्वेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोदविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु वां देवसखः कीर्तिश्च वणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः स यदाम्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकिलीतव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ॐ इदं महालक्ष्मै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै शीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवरला तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोति जातो वनस्पतिस्तो वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद् मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूतां मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः कर्णीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु वां देवसखः कीर्तिश्च वणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुद्मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां। मनसः काममाकूतिं वाचः सत्यमसीमहि पशो नाम रूपमन्नस्य मयि श्रीः स यदाम्यसः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिगलीतव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वानि विन्देयं पुरुषानः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकामः सततं जपेत्। ॐ इदं महालक्ष्मै नमः। इति श्रीसूक्तम्।